स्वाहा। ॐ व्यानाय स्वाहा। ॐ समानाय स्वाहा। दक्षिणा। ॐ हिरण्यगर्भागर्भस्थं देवबीजं विभावसोऽनन्तमन्वल्लामतः शान्तिं प्रयच्छ मे। कृताया पूजाया साधुण्यार्थे दासक्ति दक्षिणां प्रदक्षिणा। ॐ जेतिर्धानि प्रचलन्तु श्रीकास्तानि गङ्गिरः तेषां सहस्रयोजने वदन्वानि तन्मसि। प्रदक्षिणां पूर्वक। भूर्भुवः भगवते श्रीसहिताय सर्वे आवाहित पूजित प्रतिष्ठित देवी देवताभ्यो नमः। जल। अनया पूजया भगवते श्री अग्निनारायण देवता प्रियंता नमः। हाथ जोड़ करके प्रणाम करिए। ओम अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वस्वो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवतेन्द्रो देवता वरुणो देवता कुंडस्थ देवता यज्ञनारायणाय नमः। जल। अनया पूजया भगवते श्री यज्ञपुरुषाय नमः, यज्ञनारायणाय नमः। पांच बार घी। ॐ प्रजापतये स्वाहा। ॐ विष्णवे स्वाहा। ॐ इन्द्राय स्वाहा। ॐ अग्नये स्वाहा। ॐ परमात्मने स्वाहा।